अथ शिवमहिम्ने स्तोत्रम्। नमस्कारम्। महिम्न पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तव सन्नास्त्वयि गिरः अथा वाच्य सर्वे स्वपतिपरिणामवधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपबाध परिकर अतीत पन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायं चकितमाभिधत्ते श्रुतिरपि सकस्य स्तोतव्य कतिविधगुणकस्य विषय पदे त्वर्वाचीने पतित न मनः कस्य न वच मधुस्फीता वाच परममृतं निर्मितवत स्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवत पुनामीत्यर्थेऽस्मिन् पुरमथन बोधिर्व्यवसिता तवैश्वर्यं यत् जगदौदय रक्षा प्रलयकृत त्रयी वस्तु तुभ्यस्तं त्रिषु गुणाभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशि विदधत इहैके जडधियः किमिह किं काय स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्क्यैश्वर्यै त्वयि अनवसरुदुस्थो हतधिय कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किं भयवन्तोऽपि जगता आमधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजननेकपरिकरो यतो मन्दास्तां प्रत्यमरवरसंसरत इमे त्रयी साङ्ख्यं योग पशुपतिमतिं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदैपत्यमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वयमसि पयासामर्णव इव महोक्षयखड्वाङ्गं परशुरजिनं भस्मफणिन कपालं चेतीयात् तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं ददति च भवद्भ्रूणप्रणीतां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्तरु त्वध्रुवमिदं परोधोऽभ्याद्रोभ्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मितैव स्तुवञ्चेदेन्मि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्नाद् यदुपरि विरञ्चो हरिरद परिच्छेतुं याता बनलमनलस्कन्द वपुषः ततो भक्तिश्रद्धा भरगुरुगृणदभ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुविरतिर्न फलति अयात्नादापाद्य त्रिभुवनमवैरव्यव्रतिकरं दशास्यो यद्बाहूनभृत् रणकण्डूपरवशान् चिरपद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वभक्ते त्रिपुरहरस्फूर्तिजितमिदम् अमुष्य त्वत्सेवा समधिगवसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतो विक्रमयत अलभ्या पाताले त्वदधिवसतो विक्रमयत अलभ्या पातालेऽप्यचल सचलाङ्गगुष्ठ शिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो
यपि खल यदेद्रीं सूत्राम्नो भरद परमोच्चैरपि सति मदश्चक्रे बाणपरिजनविधेयास्त्रिभुवन न तच्चित्रं तस्मिन् वरे वसितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वयि अनवति अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषयं संहृतवत् सकल्माशकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवन भयभङ्ग गभ्यसनिन असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयनो यस्य विशिखा स पश्यन्नीश त्वमितर सुरसाधारणमभूत् स्मर स्मार्तव्यात्मा न हि वशि सुपथ्य परिभव महीपादाघातात् व्रजति सहसा संशयपदं पदं विष्णुर्भ्राम्याद्भुजपरिधरु ग्रहगणां मुहुर्द्यौदोस्थं यात निभृतजटाताडितकटा जगद्रक्षायै त्वं नटसि ननुभामैव विभूता वियव्यापीतारा गणगुणित फेनोद्गमरुचि प्रवाहो वाराम्य पृषतल दुदृष्ट शिरसि ते जगद्दीपाकारं जलधिवलयं तेन कृतमीत्यये नैवो नेयं धृतमयं देव्यं तव बपु रथक्षोणीयन्ता शतधृतिगेन्द्रो धनुरथो रथाङ्गे चन्द्रार्को रथचरणपाणिशर इति दिधस्तोच्छोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयै क्रीडान्त्यो न खलु परतन्त्रा प्रबुधियः हरेस्ते साहस्रं कमलबलिमाधाय पदयोर्यदेको नेतस्मिन् निजमुदरहरन्नेत्रकमलं गतो भक्त्युद्रेकपरिणतिमशोचक्रवपुषा त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगतां क्रतोऽसोक्तै जाग्रन् त्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवं श्रुतौ श्रद्धावध्व दृढपरिकरः कर्मसु जनः क्रिया दक्षो दक्ष क्रतुपतिराधीशस्तु नुभृतां ऋषीणामार्जेत्व यं शरणदसदस्यासुरगणा क्रतुभेषत्सत्त्वः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तु श्रद्धाभिधुरमभिचाराय हिमखा प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहिद्भूतामरिरमयिषु मृष्यस्य वपुषा धनुष्पाणेयार्यातं दिवमपि सपत्राकृतममुं त्रिसन्तं देद्यापि त्यजति न मृगव्याधरभस स्वलावण्याशंसाधृतधनुष मन्नाय तृणभेत्पुरप्लष्टुं दृष्ट्वा पुरमथनपुष्पयुधमपि यदि स्त्रैणं देवीयमनिरतदेहार्धघटना दवैते त्वामधावत वरदमुग्धा युवतयः श्मशाने स्वाक्रीडा स्महरपिशाचा सहचरा श्रिता भस्मालेपस्त्रगपि नृगरोटी परिकर
अमङ्गल्यं शीलं तव भवतु नामैव बखिलं तथापि स्मर्तृष्णा वरद परमं मङ्गलमसि मन प्रत्यक्षिते सविधमवधायात्तमरुत प्रहेष्ण द्रोमाण प्रमदसलिलोत्सङ्गितदृश यदा लोक्याह्लादं हृदयैव निमज्जामृतमये दधत्यन्तस्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कं स्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः स्तवमापास्त्वं व्योम त्वमु धरणिरात्मा त्वमिति च परिच्छन्नामेव त्वयि परिणता बिभ्रतिगिर न भेद्यस्तात्वं भयमिह तुद्यत्वं न भवसि त्रयीं त्रिस्रो भृत्रिस्त्रिभुवनमथो त्रीनपिसुराः नकाराद्यैर्वर्णास्त्रिभिरभिदरधत्तीर्णविकृति तुरीयं ते धामं ध्वनिभिरबन्धुरन्धानम् मणुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदं भवय सर्वो रुद्र पशुपतिरथोग्रस महांस्तथा भीमेशानावति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं चरति देव श्रुतिरपि प्रियायास्मै धाम्ने प्रविहित नमस्मयोऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमक्षोधिष्ठाय स्मरहर महेष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयभिष्ठाय च नमो नमः सर्वस्मै ते तदधिमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते स्वसत्तद्बोधयुक्तो मृणाय नमो नमः प्रमहसि प्रदेने स्त्रैर्गुण्ये शिवाय नमो नमः कृशप्रणिति चेद क्लेशवश्यं क्वचेदं क्वच त्वदगुणी शीलोल्लङ्घिनी शाश्वतधृति इति चकित ममदीकृत्य मां भक्तिरात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगतिगरे समं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्भिं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति असुरसुरमुनीन्द्रैरचितस्येन्दुमौले ग्रथित गुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठं पुष्पदन्ताभिधानो रुचिर्मलघुभृत्यैः स्तोत्रमेतच्चकार अहरनवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धिचित्तपुमान्य स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुपुत्रवान् कीर्तिमाश्च महेशान्नापरो देवो महिम्नो नापरा स्तुति अघोरान्नापरो मन्त्रो नास्ति ततं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं यागदिका क्रिया महिम्न स्वपाठस्य कलां नाहन्ति षोडशीं कुसुमदशननामा सर्वगन्धर्वराज शिशुशशिधरमौलेर्देवदेवस्य दास
स खलु निजमहिम्नो भ्रष्ट एवाचरोषा स्तवनमिदमकार्षीद दिव्यं महिम्ना सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्य प्राञ्जलिर्नान्यचेता व्रजति शिवसमीपं किन्नरैस्तूयमान स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनोप्यं मनोहारी शिवमीश्वर वर्णनम् इत्येषा वाङ्मयी पूजा श्रीमत्शङ्करपादयो अर्पिता तेन देवेश प्रीयता मे सदाशिव तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नर सर्वपापविनिर्मुक्त शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गितेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतिपतिर्महेश इति श्रीशिवमहिम्न स्तोत्रं सम्पूर्णम्।